नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम धातुओं के बारे में जानकारी प्राप्त की है। इस पाठ में हम लकारों के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठेषु वयं धातूनां व्यवस्था कथम् अस्ति इति ज्ञातवन्तः। दशसु गणेषु 2000 धातवः कथं विभक्ताः सन्ति इत्यपि ज्ञातवन्तः। अस्मिन् अवधौ अन्यमेकं नूतनम् अंशं जानीमः। भूसत्तायां लिख अक्षर विन्यासे वद व्यक्तायां वाचि इत्यादयः धातवः सन्ति। धातूनां तथैव उपयोगः कर्तुं न शक्यते। धातोः प्रत्ययस्य लगनं कृत्वा अनन्तरं प्रयोगः करणीयः। धातोः पुरतः कथं प्रत्ययाः भवन्ति इति चेत् आरम्भे प्रथमं लकाराः भवन्ति। एते एव लादेशाः इति कथ्यन्ते। संस्कृते 10 लकाराः सन्ति। ते च के लकाराः इति चेत् लट् इत्यादयः लकाराः। अहम् इदानीं लिखामि। लट्, लिट्, लुट्, लृट्, लेट्, लोट्, लङ्, लिंग, लुंग, लृंग एवं 10 लकाराः सन्ति। लकाराणां नामानि एकवारं पठामः। अहं वदामि, भवन्तः अपि वदन्तु। लट्, लिट्, लुट्, लृट्, लेट्, लोट्, लङ्, लिङ्, लुङ्, लृङ्। लट् इत्यत्र पश्यन्तु। अत्र ल आ ट आरम्भे लकारः अस्ति। एवमेव लिट्, लुट्, लृट् इत्यादिषु अपि सर्वत्रापि लकारः अस्ति। अतः लकारः इति एकैकस्य अपि नाम। धातोः लादेशाः भवन्ति, लकाराः भवन्ति। अनन्तरं तिङ् प्रत्ययाः भवन्ति। तदनन्तरं गच्छति, पठति इत्यादीनि रूपाणि भवन्ति। एकैकस्य अपि धातोः 10 लकारेषु कीदृशानि रूपाणि भवन्ति? ते च लकाराः कस्मिन् कस्मिन् अर्थे भवन्ति इति इतः परम् अग्रे अस्माभिः ज्ञातव्यम् अस्ति। तत्पूर्वं ज्ञातव्यः कश्चन अंशः अस्ति। अत्र 10 लकाराः दर्शिताः सन्ति। कति लकाराः? 10 लकाराः अत्र दर्शिताः सन्ति। किन्तु एतेषु कश्चन लकारः, लेट् लकारः वेदे केवलम् उपयुज्यते। लेट् वेदे। लेट् लकारः छन्दोमात्र गोचरः। व्यवहारे तस्य प्रयोगः नास्ति। तर्हि कति लकाराः शिष्टाः? 9 लकाराः शिष्टाः। सत्यम्। एकः लकारः गतः, व्यवहारे नास्ति। 9 एव लकाराः शिष्टाः। परन्तु अत्र लिङ् लकारः यः अस्ति सः द्विधा भवति। एकः अस्ति विधिलिङ्, अन्यः अस्ति आशीर्लिङ्।
लिङ्लकारः द्विधा, यद्यपि लेट् लकारः गतः तथापि विधिलिङ् लकारः द्विधा भवति इति कृत्वा आहत्य 10 लकाराः शिष्टाः। कति लकाराः शिष्टाः? लट, लिट, लुट आदि 10 लकार होते हैं। सभी लकारों के नाम अभी तक आप जान लिया। इनमें से लेट लकार का प्रयोग सिर्फ वेदों में ही होता है, लेकिन लिंग लकार का विधिलिंग और आशीर्लिंग ऐसे 2 प्रकार होने से व्यवहार के लिए सिर्फ 10 लकार ही होंगे। एते लकाराः कस्मिन् कस्मिन् अर्थे भवन्ति, लकार रूपाणि कीदृशानि भवन्ति इति वयम् इतः परं जानीमः। एकस्य धातोः रूपाणि अपि उदाहरणत्वेन वयं पश्यामः। अनन्तरकालांशेषु वयम् एकैकं लकारमपि स्वीकृत्य विस्तरेण अभ्यासं करिष्यामः। तत्र प्रथमः लकारः अस्ति लट् लकारः। लट् लकारस्य प्रयोगः कुत्र भवति? वर्तमानकालार्थे तस्य प्रयोगः भवति। लड् वर्तमाने, वर्तमानकाले लट् लकारस्य प्रयोगः भवति। उदाहरणार्थं वयं भूधातुं स्वीकुर्मः। लट् लकारे भूधातोः प्रथमपुरुष एकवचनरूपं भवति भवति इति। एतस्य लट् लकारस्य प्रथमपुरुषस्य एकवचनरूपस्य ज्ञानं भवताम् अस्ति एव। भवति, रक्षति, पठति, लिखति इत्यादीनि रूपाणि। यह आप जानते हैं कि लट लकार का प्रयोग वर्तमान काल का अर्थ में होता है। इनका रूप कैसे बनते हैं यह भी आप जान लिया। वर्तमान काले लट् लकारः इति उक्तम्। यथा वर्तमान कालः अस्ति तथा कालद्वयम् अन्यदस्ति, भूतकालः भविष्यत्कालः इति। तत्र सामान्य भूतकालः इत्यर्थे लुङ् लकारः प्रयुज्यते। भूधातोः लुङ् लकारस्य प्रथमपुरुष एकवचनरूपं भवति अभूत्। नाम भूतकालः तत्र कथ्यते, भूतसामान्यः कालः। कार्यक्रमः सम्यक् अभूत्, परीक्षा अभूत्, एतादृशवाक्यानि प्रयुज्यन्ते। इदानीं एतस्य उपयोगं कृत्वा कानिचित् वाक्यानि वदामः। भवती एकं वाक्यं वदतु। मम महान् सन्तोषः अभूत्। समीचीनं। लट् लकारस्य पाठः अभूत्। हाँ, लट् लकारस्य पाठः अभूत्। अग्रे गच्छामः। भूतकालः त्रिधा इत्युक्तवान्। प्रथमः भूतकालः अस्ति सामान्यः भूतकालः। तस्मिन् अर्थे लुङ् लकारस्य प्रयोगः। अन्यः भूतकालः अस्ति अनद्यतनः भूतकालः। अद्यतनः भूतकालः न अनद्यतनः भूतकालः। अद्य प्रातःकालतः आरभ्य एतावत्पर्यन्तं यः कालः अस्ति एषः सर्वोऽपि भूतकालः अद्यतनः भूतकालः। तत् परित्यज्य ततोपि पृष्ठवर्ती कालः यः अस्ति सः अनद्यतनः भूतकालः। तस्मिन् अर्थे अनद्यतन भूतकालार्थे लङ् लकारस्य प्रयोगः। रूपं भवति अभवत्। यथा ह्यः नगरे सङ्गीतकार्यक्रमः अभवत्। परह्यः मार्गे काचित् दुर्घटना अभवत्। तत्र गोविन्दः व्रणितः अभवत्। गतवर्षे निर्वाचनम् अभवत्।
वर्षद्वयात् पूर्वं मम विवाहः अभवत्। एतेनैव क्रमेण अगच्छत्, अपठत्, अलिखत् इत्यादीनि रूपाणि अपि भवन्तः जानन्ति एव, तेषां प्रयोगमपि जानन्ति एव। अतः अधिकम् उदाहरणं न वदामि, अग्रे गच्छामः। तृतीयः कालः अस्ति परोक्षः भूतकालः। कः अर्थः? परोक्षः भूतकालः, यः अस्माकं प्रत्यक्षः नासीदेव, तादृशः कालः। तन्नाम अत्यन्तं पुरातनकाले प्रवृत्तः इत्यर्थे, वयं न दृष्टवन्तः एव, तादृशे अर्थे। यथा रामो नाम राजा बभूव, वयं रामं दृष्टवन्तः वा? न दृष्टवन्तः। रामो नाम राजा बभूव। द्वापरायुगे श्रीकृष्णः बभूव। एवं यत् अत्यन्तं पूर्वं प्रवृत्तं, तस्मिन् अर्थे लिट् लकारस्य प्रयोगः क्रियते। रूपं तु भवति बभूव। कृतयुगे हिरण्यकशिपुः नाम राक्षसः बभूव। एतेन क्रमेण वाक्यानि भवन्ति। भवन्तः अपि एकमेकं वाक्यं वदन्तु। भवती वदतु। धारानगरे भोजराजः बभूव। उत्तमम्। भोजराजस्य आस्थाने कविकुलगुरुः कालिदासः बभूव। समीचीनम्। अयोध्यायां श्रीरामः बभूव। कुम्भकर्णः लङ्कानगरे बभूव। मथुरायां कंसः बभूव। पूर्वं भारद्वाजमुनिः बभूव। सीता अशोकवने बभूव। मिथिलानगरे जनकराजः बभूव। पाटलीपुत्रे चाणक्यः बभूव। व्यासमहर्षिः द्वापरयुगे बभूव। विजयनगरे श्रीकृष्णदेवरायः बभूव। पट् धातोः लिट् रूपं किं भवति? समीचीनं। पठ धातोः रूपं भवति पपाठ एवं। गम् धातोः किं रूपं भवति? गम् धातोः भवति जगाम इति रूपं भवति। हस धातोः रूपं भवति जहास इति। एवमेव चकार, जगाम, लिलेक, ररक्ष, तुतोष, पुपोष इत्यादीनि अनेकानि रूपाणि भवन्ति। वयम् अग्रे ज्ञास्यामः। यद्यपि भूतकाले त्रयः लकाराः प्रयुज्यन्ते, तत्र भेदः अस्ति इति सर्वं वर्णितं, किन्तु व्यवहारे सः भेदः सामान्यतः न अनुस्रियते। भूतकालार्थे त्रयः अपि लकाराः प्रयुज्यन्ते, अविशेषेण तेषां प्रयोगः अपि दृश्यते। भूतकाल का अर्थ में थोड़ा सा अर्थभेद होते हुए भी लिट, लंग और लुंग इन तीनों लकारों का प्रयोग होता है। अनन्तरम् अस्ति भविष्यत् कालः। यथा भूतकाले त्रैविध्यम् अस्ति, तथा भविष्यत् काले द्वैविध्यम् अस्ति। द्विविधः भविष्यत् कालः। तत्र प्रथमः अस्ति अनद्यतनः भविष्यत् कालः, नाम अद्य न, अनद्यतनः भविष्यत् कालः। तस्मिन् अर्थे अनद्यतन भविष्यत् काले लुट् लकारः प्रयुज्यते। लुट् लकारस्य प्रथमपुरुष एकवचन रूपं भवति भविता इति। भविता, भवितारौ, भवितारः इति प्रकारेण अन्यानि रूपाणि भवन्ति। भविता इति एकवचन रूपम्। कथं वाक्यप्रयोगः करणीयः? अनद्यतन भविष्यत् कालः। श्वः कार्यक्रमः भविता। आगामि सप्ताहे संगीतोत्सवः भविता। आगामि वर्षे
मम मित्रस्य रामकृष्णस्य विवाहः भविता। एतादृशानि कानिचित् वाक्यानि भवन्तः अपि वदन्तु, भवती वदतु। आगामी पक्षे सम्भाषणशिबिरं भविता। समीचीनम्। श्रावणमासे संस्कृतदिनं भविता। उत्तमम्। आगामी मासे मम अनुजायाः विवाहः भविता। श्वः मम जन्मदिनोत्सवः भविता। आगामी मासे मम चित्रकला प्रदर्शनं भविता। ओ चित्रकला प्रदर्शनं भविता, समीचीनम्। भानुवासरे सङ्गीतकार्यक्रमः भविता। आगामी सप्ताहे मम गृहे एकः विशेषकार्यक्रमः भविता। आगामी मासे मम परीक्षा भविता। आगामी मासे रथोत्सवः भविता। आगामी सप्ताहे नृत्यकार्यक्रमः भविता। आगामी वर्षे विदेशगमनं भविता। समीचीनं। सर्वेषु वाक्येषु आगामी वर्षे आगामी मासे इति प्रयोगः करणीयः एव इति नियमः नास्ति। श्वः भविता, परश्वः भविता एवमपि वक्तुं शक्यते। अनद्यतन भविष्यत्काले लुट्लकारस्य प्रयोगः भवति इति वयं ज्ञातवन्तः। तद्भिन्ने भविष्यत्काले अन्यत्र सामान्ये लृट्लकारस्य प्रयोगः भवति। एतस्य रूपाणि तु वयं जानीमः एव। यथा भविष्यति, पठति, पठिष्यति, हसति, हसिष्यति, खादति, खादिष्यति एवं रूपाणि भवन्ति, वयं जानीमः एव। कस्मिन् अर्थे? सामान्य भविष्यत्कालार्थे लृट्लकारस्य प्रयोगः भवति। अस्मिन्नपि विषये तथैव। यद्यपि अनद्यतन भविष्यत्काले लुट्लकारस्य प्रयोगः, सामान्य भविष्यत्काले लृट्लकारस्य प्रयोगः इति कश्चन नियमः अस्ति, किन्तु सर्वत्रापि तस्य अनुसरणं क्रियते एव इति नास्ति। अविशेषेण द्वयोरपि प्रयोगः दृश्यते एव। एवञ्च वर्तमानकाले लट्लकारः, भूतकाले लिट्लकारः, लङ्लकारः, लुङ्लकारः, भविष्यत्काले लुट्लकारः, लृट्लकारः एवं प्रयोगः भवति इति वयं ज्ञातवन्तः। किन्तु अन्येपि लकाराः सन्ति। तेषां प्रयोगः कथम् इति चेत् सर्वेपि लकाराः कालवाचकाः एव इति न। अन्ये यथा लिङ् इत्यादयः लकाराः अन्येषु अर्थेषु उपयुज्यन्ते। विद्यादिषु अर्थेषु लिङ्लकारः, लोट्लकारोऽपि तस्मिन्नेव अर्थे प्रयुज्यते, लृङ्लकारः अन्यस्मिन् अर्थे प्रयुज्यते। एतत् सर्वमपि कथमिति वयम् अन्यस्मिन् अवधौ ज्ञास्यामः। भविष्यत काल का अर्थ में तो लुट और लृट ऐसे दो लकारों का प्रयोग किया जाता है। अभी तक यह भी आपने जान लिया। दूसरे लकारों के बारे में हम अगले पाठ में जानकारी प्राप्त करेंगे। सेवितव्यो महावृक्षः, सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, फलच्छाया समन्वितः। यदि दैवात् फलं नास्ति, यदि दैवात् फलं नास्ति, छाया केन निवार्यते, छाया केन निवार्यते। सेवितव्यो महावृक्षः,
फलच्छाया समन्वितः यदि दैवात् फलं नास्ति छाया केन निवार्यते। यदि कस्यचित् आश्रयः स्वीकरणीयः अस्ति तर्हि अस्माभिः सामान्यस्य आश्रयः न स्वीकरणीयः, महतः एव आश्रयः स्वीकरणीयः। यथा सुभाषितकारः एकाम् उपमां दर्शयति। वृक्षः यदि सेवितव्यः अस्ति तर्हि सामान्यः वृक्षः न सेवितव्यः, फलच्छाया समन्वितः महावृक्षः एव सेवितव्यः। तादृशस्य वृक्षस्य अधः एव गत्वा अस्माभिः स्थातव्यं। किमर्थम्? अकस्मात् दैवात् यदि फलं न लब्धं तर्हि अपि छाया केन निवार्यते? छायारूपः आश्रयः तु लभ्यते एव। एवमेव महापुरुषस्य आश्रयं यदि प्राप्नुमः तर्हि किञ्चिद्वा आश्रयः लभ्यते एव, किञ्चिद्वा फलम् अस्माभिः प्राप्यते एव। यदि वृक्ष का आश्रय लेना है तो फल, छाया आदि से बड़ा हुआ वृक्ष का ही आश्रय लेना, क्योंकि दैव योग से हमें फल ना मिला तो भी छाया तो मिलती ही है, उसको कोई नहीं रोक सकता है। कहने का तात्पर्य यह है कि हमें किसी का आश्रय लेना है तो महापुरुष का ही आश्रय लेना, दूसरे सामान्य लोगों का नहीं। महापुरुष का आश्रय लेने से कुछ न कुछ अवश्य प्राप्त होता है। महर्षिः शुकः महान् तपस्वी। सः प्रापंचिकेभ्यः विषयेभ्यः विरक्तः सन् तपः आचरति स्म। देवलोकस्य अप्सराः रम्भा तस्य तपोभङ्गं कर्तुम् इष्टवती। अतः तस्य समीपमागत्य स्वीय हावभावादि विलासैः तस्य मनः आक्रष्टुं प्रयत्नं कृतवती। किन्तु महर्षिः शुकः विचलितः न अभवत्। तथापि रम्भा स्वीयं प्रयत्नं न त्यक्तवती। तदा शुकः एव तां पृष्टवान्, देवी किमर्थं मम मनः आक्रष्टुं प्रयत्नं करोति इति। तदा रम्भा तम् उक्तवती, अहं भवतः तादृशं रसपानं कारयितुम् इच्छामि यत् भवता जीवने कदापि न कृतम् इति। किन्तु शुकः उक्तवान्, देवी मुकुन्दपदसेवन रूपं रसपानम् अहं प्रतिक्षणमपि कुर्वन्नेव अस्मि, तस्मात् सुखात् अहं क्षणमपि वञ्चितः भवितुं न इच्छामि इति। तथापि रम्भा स्वप्रयत्नं न त्यक्तवती। रम्भा निराशा न अभवत्। सा स्वीयं सौन्दर्यं विविधैः प्रकारैः वर्णयितुम् आरब्धवती। तम् उक्तवती च, भवान् नारी शरीरस्पर्शस्य सुखं न जानाति, तादृशं सुखं यदि न अनुभवति तर्हि भवतः जीवनमेव व्यर्थम् इति। तदा तु शुकमहर्षिः विनयेन उक्तवान्, देवी भवत्याः वचनादेव अहं ज्ञातवान् यत् नारी शरीरस्पर्शस्य तादृशं सुखं भवति इति। अस्तु, यदि शक्यम् अहमपि तादृशं सुखम् अनुभवितुम् इच्छामि। तदर्थं यदि भगवत्कृपया पुनरपि मम मनुष्यजन्म भवेत् तर्हि अहं तदा तु भवादृश्याः पूज्यायाः मातुः उदरे 9 मासपर्यन्तम् उषित्वा एतद् सुखम् अनुभविष्यामि। इदानीं तु मया तपः एव आचरणीयं, क्षन्तव्यः अयं जनः इति। परमज्ञानिना शुकदेवेन नारीशरीरस्य निन्दनमपि न कृतं, स्वनिष्ठातः विचलनमपि न कृतम्। एतेन विस्मिता सती रम्भा स्वीयं प्रयत्नं तत्र एव परित्यज्य
स्वर्गलोकं प्रतिगतवती शुकमहर्षिः अपि स्वीयं तपः अनुवर्तितवान्। धन्यवादः। नमो नमः। इसी के साथ हम यह पाठ यहीं पे समाप्त करते हैं। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।